शुद्धोदकेन स्नानं समर्पयामि अथ पंचामृत स्नानम् आप्यायस्येति क्षीरम् आप्यायस्व समेतथे विश्वतस्सोमविष्णुयम् भवावाजस्य सङ्गधे दुर्गामल्लेश्वर स्वामिने नमः क्षीरेण स्तपयामि आप्यायस्व समेतथे विश्वतस्सोमविष्णुयम् भवावाजस्य सङ्गधे अकारिणं विष्णोरस्वस्य वागिनः शिराभिनो मुखाकरतु प्रणआयुपुंसितार्यतु दुर्गामल्लेश्वरस्वामिने नमः दधिस्नानं समर्पयामि शुक्रमसि ज्योतिरसि तेजोसि क्षेत्रेण पवित्रेण असो सूर्यस्य रश्मिभिः शुक्रमसि ज्योतिरसि तेजोसि देवो वदविदोक्स् पुनः त्वच्छित्रेण पवित्रेण वसः सूर्यस्य रश्मिभिः दुर्गामल्लेश्वरस्वामिने नमः इति आद्येन स्तपयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वदविदोस् पुनः त्वच्छित्रेण पवित्रेण वसः सूर्यस्य रश्मिभिः दुर्गामल्लेश्वराय नमः आज्येन स्नानं समर्पयामि मधुवातारतायते मधुक्षिरन्ति सिन्धवः माघ्येन स्पृशौषधि मधुनक्तमधुवशि मधुभक्ताद्धिवगं रजः मधुद्योरस्मनः पिता मधुमान्नो वनस्पतिर्मधुमागुन्नस्तु सूर्यः माध्वेर्गावो भवन्तु नः दुर्गामल्लेश्वरस्वामिने नमः मधुस्नानं समर्पयामि स्वाधुः पवस्य दिव्याय जन्मने स्वाधुर्विन्द्राय सह स्वाधुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्मदाभ्यः शक्करेण स्तपयामि ताश्चक्करा भवन्तश्चक्करा इति शक्करेण स्तपयामि स्नानं చిన్న డబ్బాలో తినమన్నది मधुस्नानं समर्पयामि इति फलोदकं याः फलनीर्याः फलापुष्पायाश्च पुष्पिणीः मुञ्जन्वगं नसः फलं मनोरथफलं पुत्रपौत्रप्रवर्धनं यस्मात् तस्मात् शिवं मे स्यात् तस्यान्तिं प्रयस्य मे दुर्गामल्लेश्वरस्वामिने नमः इति फलोदकेन स्तपयामि अतः नमकपारायणाविधानेन स्नानमहं करिष्ये ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो दैशवे नमः नमस्ते अस्तु धन्मने बाहुभ्यामुदते नमः या तैषुषि पदमा शिवं बभूवते धनुः शिवासुरव्यागातवतगानो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवा सन्दमया गिरिशन्दाभिजाकसी यामिषं गिरिशन्दहस्ते एभिवर्षस्तवे
शिवाङ्गिरित्रतां गुरुमाहि पुंसीः पुरुषं जगतु शिवेन वचसा त्वा गिरिशाच्छापथामसि यथा नः सर्वमिज्जगतगश्मकुं सुमनासतु अध्यमोचदध्यभक्तः प्रथमोहदैव्याभिषको अहीकुश्च सत्त्वाञ्जम्भगं सत्त्वाश्च गातु धान्यः असौ यस्थाम्रौ वर्णमुतवपुरुष्यमङ्गलः एचे मागुं रुद्राभिदो दिक्षुश्रिता सहस्रसो वैशाखं हेडैमहे सर्पदनीरग्रीवो विलाहितः उदैनं गोपा त्रिषण्णतहार्यः विश्वाभूतानि दृष्ट्वा प्रणयादिनः नमो अस्तु नीलग्रीवाकसहस्राक्षाय मीरुषे प्रमञ्च धन्वनस्त्वमभयोरात्रियोर्ज्याम् अवदत्यधनुष्वगं सहस्राक्षसतेषुधे विद्यं धनः कपट्टिनो विशल्यो बाणवागम्बुतः याते हेतर्मे हृष्टमहस्ते बभूवते तनुः नमस्ते स्वायुधाय अनाददाय विष्णवे परिते धन्मनो हेतिरस्मान् वृणक्ति विश्वतः शम्भवे नमः त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतगे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतगे नमो नमः सस्पिञ्जराय द्विषीमते पथीनां बभृशाय विव्याधिनेन्नानां पतगे नमो नमो हरिकेशायोपवीतिने पृष्ठानां पतगे नमो नमो भवस्य हेत्यै जगतां पतगे नमो नमो रुद्राय तथा विनेक्षेत्राणां पतगे नमो नमः सूताय हन्त्याय वनानां पतगे नमो नमो रोहिताय स्तपतगे पतगे नमो नमो मन्त्रिणे वाणिजाय कक्षानां पतगे नमो नमो भुवन्तगे वारिवस्कृताय औषधीनां पतगे नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतगे नमो नमः कृष्णवीताय धावते सत्त्वनां पतगे नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतगे नमो नमः ककुभाग निषङ्गिने एस्तेनानां पतगे नमो नमो निषङ्गिनिषिधिमते तस्कराणां पतगे नमो नमो वञ्चते परिवञ्चते सायूनां पतगे नमो नमो निचेरवे परिचरागारण्यानां शुकाभिभ्यो जगागुंसभ्यो मुष्णतां पतगे नमो नमः असिमभ्यो नक्तं जरज्ञः प्रकृन्तानां उष्णीषणे गिरिचराय गुलुञ्छानां पतगे नमो नमः इषमभ्यो तन्वाविभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधा नमो नमः आयुष्यभ्यो विश्वजगद्भ्यश्च वो नमो नमो अस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमः शिष्टभ्यो दावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानीभ्यश्च वो क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषकृभ्यो दण्डकृभ्यश्च वो नमो नमो मृगैभ्यस्परिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतगे च नमो नीलग्रीवाय च तितिकण्ठाय च कपत्तिने च युक्तकेशाय च नमः सहस्राक्षाय च ततधन्वने च नमो गिरिशाय च विष्ठाय नमो मेधुष्टमाय देशुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च बर्हीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आसवे च गिराय च नमः शीघ्रियाय च दीर्घ्याय च नमः ऊर्म्याय च वस्पन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगम्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः गुरुवर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च
नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुसेनाय च सुरथाय च नमः शूराय च वभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दन्तव्याय च हरण्याय च नमो सृष्टवे च प्रमृताय च नमो दूताय च प्रहिताय च नमो निषङ्गने च श्रीमते च नमस्तीक्ष्णीशवेताय धने च नमः स्वागताय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमो नाट्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वश्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्र्याय च रत्याय च नमो वाट्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च हरों हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमस्तेभ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः तार्याय च लाघ्याय च नमः शिष्प्याय च फेन्याय च नमः शिखत्याय च प्रभाक्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकुंसिलाय च क्षेनाय च नमो गोष्ठ्याय च कुष्ट्याय च नमः स्तल्प्याय च गैह्याय च नमः काट्याय च कह्वरेष्ठाय च नमो हृदयाय च त्रिवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शिष्ट्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमो ऊर्म्याय च शून्याय च नमः पर्ण्याय च पर्णसत्याय च नमो पगरमानाय च अभिघ्नते च नमः खिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिरहतेभ्यो नमः आमीवत्केभ्यः द्रापेन्धस्पदे दरिद्रं नीललोहिता येषां पुरुषाणां येषां पशूनां माभेर्मा रोमो येषां निन्यनां मदो याते रुद्रशिवा तनोः शिवा विस्वाह वेषति शिवा रुद्रस्य वेषति तयानो मृडजेवसे इमां रुद्राय नवसे कृष्णे क्षेत्रीराय प्रभरामहे मुदं यथा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामेऽस्मिन्ननातुरम् मृडानो रुद्रोदनो मयि स्मृतिक्षेद्वीराय नमसा विधेमते यस्यं जयोश्च मनरागिते विततस्यामदवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानभुक्षन्तमुदमानभुक्षितं मानो वदेहि पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीर्षः मानस्तोकेतनगे मान आयुष्मानो गोचुमानो अश्वे श्रीर्षः वीरान्मानो रुद्रभामितोर्वदेहविष्मन्तो नमसा विधेमते आरात्ते गोघ्नोदवो ऋषिघ्ने क्षेद्वीराय नमस्मेते अस्तु रक्षाचनो अजितदैव ब्रूह्यदाचनः श्रम यच्छद्विपरः स्तुहि श्रुतङ्गर्तसतं युवानमृगन्न भीमबुभत्नुमुग्रं मृडाचरित्रे रुद्रस्तवानोरण्यन्ते अस्मिन्नपवन्तु सेनाः अवस्थिरामकवध्वस्तनुष्वमेध्वस्तोकाय तनयाय मृडया मेधुष्टमसि पदमसि वोनः सुमना भव रमे वृक्षायुधं निधाय कृत्तिं वसानाचर्पिणाकं बिभ्रदाभिः विकीर्तविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रगुं हेतयोऽस्मिन्नपवन्तु ताः सहस्राणि सहस्रता बाहुवोस्तव हेतकः तासामीशानो भगवः प्राचीनां काकृतिः सहस्राणि सहस्रसोऽरुद्रादिभूम्याः तेषां सहस्रयोजने वसन्वारतन्वसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाः श्रुतिकण्ठाः सर्वाधक्षमातराः नीलग्रीवाः श्रुतिकण्ठा दिवकं रुद्रापश्रिताः ये वृक्षेषु तस्मिन्यरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशकपर्तिनः पात्रेषु विपदो जनानो ये पथां वचरक्षय ऐरप्रदायभ्युतः ये तीर्थानि प्रचरन्तु शुकावन्तो निषङ्गिनः एतावन्तस्य भूयागुं सच्युतोरुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानधन्वसि नमो रुद्रेभ्यो ये पृथिव्यां ये एन्तरिक्षे विषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचेत सुदीचेतसोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु देयं विष्णो यश्च नोद्वेष्टितं भोजं वेदधामि त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीमामृतादु